श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन इषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूयं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चमु यूयं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काजिराजश्च वीर्यवान् कुन्तिभोजश्च शैलश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौदाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सैर्वगेव महारथः. My name is Sriman. I am in 5th class. My school name is MP Sarapalli. My name is Samanvita. I am 3rd class. My school name is MP Sarapalli. Father. My father name is Parsharamulu. My mother name is Nirosha.